श्रीगुरुभ्यो नमः। हरिः ओम्। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। अग्निर्वा अपमायतनम् आयतनवान् भवति। योऽग्निरायतनं वेद आयतनवान् भवति। आपो वा अग्निरायतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। वायुर्वा अपमायतनम् आयतनवान् भवति। यो वायोरायतनं वेद आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। असौ वै तपन्नपमायतनम् आयतनवान् भवति। यो मुष्यतपतायतनं वेद आयतनवान् भवति। आपो वा अमुष्यतपतायतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपमायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपमायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपमायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। य एवं वेद योपमायतनं वेद आयतनवान् भवति। संवत्सरो वा अपमायतनम् आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति। य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सर्वं श्रीकृष्णार्पणमस्तु।